को दुखो अनरियो अनत संहितो एते ते भिक्खवे उभो अन्ते अनुपगम्म मज्जिमा पटिपदा तथागतेन अभिसंबुद्धा चक्षुकर्णी ज्ञानकर्णी उपसमाय अभिज्ञाय संबोधाय निब्बानाय संवत्ति कतमाच सा भिक्खवे मज्जिमा पटिपदा तथागतेन अभिसंबुद्धा चक्षुकर्णी ज्ञानकर्णी उपसमाय अभिज्ञाय संबोधाय निब्बानाय संवत्ति अयमेव अरियो अट्टङ्गिको मग्गो सीयतीदं सम्मा दिट्ठि सम्मा संकप्पो सम्मा वाचा सम्मा कम्मन्तो सम्मा आजीवो सम्मा वायामो सम्मा सति सम्मा समाधि अयं को सा भिक्खवे मज्जिमा पटिपदा तथागतेन अभिसंबुद्धा चक्षुकर्णी ज्ञानकर्णी उपसमाय अभिज्ञाय संबोधाय निब्बानाय संवत्ति
इदं कोपन भिक्खवे दुःखं अरिय सत्यं जातिपि दुःखा जरापि दुःखा व्याधिपि दुःखो मरणंपि दुःखम् अप्येहि संपयोगो दुःखो पियेहि विपयोगो दुःखो यं पिच्चं न लभति तंपि दुःखं संकित्तेन पञ्चुपादानस्कन्धा दुःखा इदं कोपन भिक्खवे दुःख समुदयं अरिय सत्यं यायं तन्हा पूनो भविका नन्दिराग सहगता तत्र तत्राभिनन्दिनी सीयतीदं कामतन्हा भवतन्हा विभवतन्हा इदं कोपन भिक्खवे दुःख निरोधं अरिय सत्यं यो तस्सायेव तन्हाय अशेष विराग निरोधो जागो पटिनिस्सको मुक्ति अनालयो इदं कोपन भिक्खवे दुःख निरोधगामिनी पटिपदा अरिय सत्यं अयमेव अरियो अट्ठंगिको मग्गो सेयतीदं सम्मादिट्ठी सम्मा संकप्पो सम्मा वाचा सम्मा कम्मन्तो सम्मा आजीवो सम्मा वायामो सम्मा सती
सम्मा समाधि। इदं दुःखं हर्य सच्चन्ति मे भिक्खवे पुब्बे अननुस्सुतेषु धम्मेषु चक्कुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विद्या उदपादि आलोको उदपादि। संकोपनिदं दुःखं हर्य सच्चं परिज्ञेयन्ति मे भिक्खवे पुब्बे अननुस्सुतेषु धम्मेषु चक्कुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विद्या उदपादि आलोको उदपादि। तंकोपनिदं दुःखं हर्य सच्चं परिज्ञातन्ति मे भिक्खवे पुब्बे अननुस्सुतेषु धम्मेषु चक्कुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विद्या उदपादि आलोको उदपादि। इदं दुःख समुदयं हर्य सच्चन्ति मे भिक्खवे पुब्बे अननुस्सुतेषु धम्मेषु चक्कुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि
විජ්ජා උදපාදි ආලෝකෝ උදපාදි පනිදං දුක්ඛ සමුදයං අරිය සත්‍යං පහතබ්බන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සුතේසු ධම්මේසු උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි පනිදං දුක්ඛ සමුදයං අරිය සත්‍යං පහීනන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සුතේසු ධම්මේසු චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි ඉදං දුක්ඛ නිරෝධං අරිය සත්‍යන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සුතේසු ධම්මේසු චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විජ්ජා උදපාදි ආලෝකෝ උදපාදි පනිදං දුක්ඛ නිරෝධං අරිය සත්‍යං සච්චිකාතබ්බන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සුතේසු ධම්මේසු චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි
පනිදං දුක්ඛ නිරෝධං අරිය සත්‍යං සච්චි කතන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සුතේසු ධම්මේසු චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි ඉදං දුක්ඛ නිරෝධ ගාමිනී පටිපදා අරිය සච්ඡන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සුතේසු ධම්මේසු චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි තංකෝ පනිදං දුක්ඛ නිරෝධ ගාමිනී පටිපදා අරිය සත්‍යං භාවේ තබ්බන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සුතේසු ධම්මේසු චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි පනිදං දුක්ඛ නිරෝධ ගාමිනී පටිපදා අරිය සත්‍යං භාවිතන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සතේසු ධම්මේසු චක්කුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විචා උදපාදි ආලෝකෝ උදපාදි යාවකීවංච මේ භික්ඛවේ ඉමේසු චතුසු වරිය සච්චේසු ඒවන්ති පරිවට්ටං ද්වාදසාකාරං යථා භූතං ඥාන දස්සනං
सुविशुद्धं अहोसि नेवतावाहं भिक्खवे सदेवके लोके समारके सब्रह्मके सत्समनः ब्राह्मणिया पजाय सदेव मनुष्याय अनुत्तरं सम्मा सम्बोधिं अभिसम्बुद्धो पच्चन्यासिं यतो च घूमे भिक्खवे इमेषु चतुषु आर्यसत्येषु एवन्ति परिवर्तं द्वादशाकारं यथा भूतं ज्ञानदर्शनं सुविशुद्धं अहोसि अताहं भिक्खवे सदेवके लोके समारके सब्रह्मके सत्समनः ब्राह्मणिया पजाय सदेव मनुष्याय अनुत्तरं सम्मा सम्बोधिं अभिसम्बुद्धो पच्चन्यासिं ज्ञानञ्च पनमेदसनं उदपादि अकुप्पामे चेतो विमुक्ति अयमन्तिमा जाति नत्तिदानी पुनः भवति इदमवोच भगवान् आत्मना पञ्चवक्या भिक्खु भगवतो भासितम् अभिनन्दन्ति इमस्मिञ्च पनवेयाकरणस्मिन् भञ्जमाने आयस्मतो कुण्डन्यस्य विरजं वीतमलं धम्मचक्षुम् उदपादि यं किञ्चित्
समुदय धम्मं सब्बं तं निरोध धम्मन्ति। पवत्तिते च पन भगवता धम्मचक्रे भूमा देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् भूमानं देवानं सद्दं सुत्वा चातुं महाराजिका देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् चातुं महाराजिकानं देवानं सद्दं सुत्वा तावतीं सा देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् तावतीं सानं देवानं सद्दं सुत्वा यामा देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन्
यामानं देवानं सद्दं सुत्वा तुसिता देवा सद्मनुस्सा वेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवतितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् तुसितानं देवानं सद्दं सुत्वा निम्मानरति देवा सद् मनुस्सा वेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवतितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् निम्मानरतीनां देवानां सद्दं सुत्वा परनिम्मितवसवत्तिनो देवा सद्मनुस्सा वेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवतितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् परनिम्मितवसवत्तीनां देवानां सद्दं सुत्वा ब्रह्मपारी सज्जा देवा सद्मनुस्सा वेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवतितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् ब्रह्मपारी सज्जानं देवानां सद्दं सुत्वा ब्रह्मपुरोहिता देवा सद्मनुस्सा वेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवतितं अपतिवत्यं समनेन वा ब्राह्मणेन वा
देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् ब्रह्मपुरोहितानां देवानां सद्दं श्रुत्वा महाब्रह्मा देवा सद्मनुस्सावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् महाब्रह्माणं देवानां सद्दं श्रुत्वा परित्ताभा देवा सद्मनुस्सावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् परित्ताभानं देवानां सद्दं श्रुत्वा अपमानभा देवा सद्मनुस्सावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् अपमानभानं देवानां सद्दं श्रुत्वा आभस्सरा देवा सद्मनुस्सावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् आभस्सराणां देवानां सद्दं श्रुत्वा परित्तशुभा देवा सद्मनुस्सावेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये
अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् परित्तसुभानं देवानं सद्दं सुत्वा अपमानसुभा देवा सद्मनुस्सावेसुं एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् अपमानसुभानं देवानं सद्दं सुत्वा शुभखिन्नका देवा सद्मनुस्सावेसुं एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् शुभकिन्नकानां देवानां सद्दं सुत्वा वेहप्पला देवा सद्मनुस्सावेसुं एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् वेहप्पलानं देवानं सद्दं सुत्वा अविहा देवा सद्मनुस्सावेसुं एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् अविहानं देवानं सद्दं सुत्वा अतप्पा देवा सद्मनुस्सावेसुं एतं भगवता वाराणस्यां
इसिपतने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् अतपानं देवानं सद्दं सुत्वा सुदस्सा देवा सद्मनुस्सा वेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् सुदस्सानं देवानं सद्दं सुत्वा सुदस्सी देवा सद्मनुस्सा वेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् सुदस्सेनं देवानं सद्दं सुत्वा अकनिष्ठका देवा सद्मनुस्सा वेसुम् एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् इतिहतेन खनेन तेन मुहूर्तेन याव ब्रह्मलोका सद्दो अभुगज्जी अयञ्च दशसहस्री लोकधातु संकम्पी संपकम्पी संपवेदी अपमानो च उलारो
සෝ ලෝකේ පාතුර හෝසී අතික්කම්ම දේවානං දේවානු භාවන්ති අතකෝ භගවා උදානං උදානේසී අඤ්ඤාසේවත භෝ කොණ්ඩඤ්ඤෝ අඤ්ඤාසේවත භෝ කොණ්ඩඤ්ඤෝති ඉති හිදං ආයස්මතෝ කොණ්ඩඤ්ඤස්ස අඤ්ඤා කොණ්ඩඤ්ඤෝ ත්වේව නාමං අහෝ